उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्ताभासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गणवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननम् संज्ञयः पते नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो दिव्याति लभते विद्यां धनाति लभते धनम् पुत्राति लभते पुत्रान्